अभिवादे अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। भाजपा सांसदानां कार्यशालायाः अन्तिमदिनम् अद्य। प्रधानमन्त्रिणः नरेन्द्रमोदिनः उपस्थितौ प्रथमे दिने तावत् वस्तुसेवाकरपुनरीक्षणे अथ प्रशासननीतिः समेत्य अन्येषु प्रकरणेषु अपि अभवत् विचारः। बिहारराज्ये गहन पुनरीक्षणक्रमे अद्य शीर्षन्यायालये भवेत् वादश्रवणम्। विगते वादश्रवणे आपत्ति इत्यादीनां प्रविष्टेः दिनाङ्कम् अग्रे सारयितुं शीर्षन्यायालयेन निराकृतमासीत्। संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतिः हमास समूहाय अन्तिमसमाह्वानं प्रदत्तवान्। असौ उक्तवान् बन्धकान् यदि न परित्यजन्ति तर्हि गभीरपरिणामान् सम्मुखीकुर्युः। हमास पक्षतः विचारयामः इति उत्तरं समागतम्। भारतं समेत्य विश्वस्य अनेकेषु देशेषु दृष्टिङ्गतः पूर्णचन्द्रग्रहणं। ग्रहणस्य दृश्याङ्कनं जनाः छायाङ्कनयन्त्रेषु कृतवन्तः। भारतीयेन हॉकी दलेन 4-1 इत्यन्तरालेन जितः हीरो एशिया चषकः। 26-2000तमे वर्षे विश्वचषके स्पर्धार्थम् अर्हं जातम् एतत् दलम्। प्रधानमन्त्री मोदी एतत् हि गौरवक्षणत्वेन सूचितवान्। सिनर इत्येतं पराजित्य स्पेन् देशीयः अल्कराज इत्यसौ जितवान् US ओपन इति कीर्तिमानम्। विश्वे उत्कृष्टक्रीडकस्य अपि कीर्तिमानम् अल्कराज इत्यनेन अधिगतम्। रविवासरे संसद परिसरस्थिते GMC बालयोगी सभागारे राष्ट्रीय जनतान्त्रिकसंयुतेः सांसदानां कार्यशालायाः समारम्भः अभवत्। कार्यशालायाः अवधौ तादृशमेकं दृश्यं सर्वसमक्षमागतं यदधिकृत्य भाजपेति दलीयाः सर्वदा गर्वम् अनुभवेयुः। वस्तुतः कार्यशालायां प्रधानमन्त्री नरेन्द्र मोदी सांसदत्वेन अन्तिमपङ्क्तौ उपविष्टवान्। शीर्षनेतुः एतादृशी सरलता, अनुशासनम्, आचरणपुरस्सरं च शिक्षणं सर्वैः प्रशंस्यमानम्। साधारणः सन् कश्चन असाधारणः कथं भवति इत्थमिति दृष्टिङ्गतः वस्तुतः। तावदद्य कार्यशालायाः अन्तिमं दिनमस्ति। कार्यशालायां भाजपा नेतृभिः विविधविषयेषु विचाराः कृताः। अद्यापि तदनुवर्तनं भवेत् इति कथ्यमानमस्ति। सर्वोच्चन्यायालयः अद्य बिहारराज्ये SIR इत्येतं सम्बद्धं प्रकरणम् अभिलक्ष्य निर्वाचनायोगस्य निर्णयं विरुध्य प्रस्तावितासु याचिकासु वादश्रवणं कुर्यात्। न्यायाधीशयोः सूर्यकान्त बागची इत्यनयोः प्रमुखः पीठः अस्मिन् प्रकरणे वादश्रवणं कुर्यात्। अवधातव्यं यत् बिहारराज्ये विशेषगहनपुनरीक्षणप्रक्रियायाः समारम्भः जून् मासस्य 24 दिनाङ्के जातः। तावतेतां प्रक्रियां विरुध्य अनेकाः याचिकाः सम्प्रस्तुताः आसन्। अधुना अन्तिमां मतदातृसूचीं यावत् एतस्य मासस्य 30 दिनाङ्के प्रख्यापिता भविष्यति इति कथ्यमानमस्ति। एतस्य वर्षस्य द्वितीयम् अन्तिमं च चन्द्रग्रहणं भाद्रपदमासस्य शुक्लपक्षस्य पूर्णिमातिथौ अर्थात् गतरात्रौ समभवत्। ग्रहणकालः रात्रौ प्रायः 10 सार्धैकवादनं यावत् अवर्तत। 3.5 यावत् ग्रहणमेतत् संवृत्तम्। दिल्ली, कोलकाता, बेङ्गलूरु, हैदराबाद, जयपुर, गुवाहाटी इत्येतानि नगराणि समेत्य प्रायः सर्वनगरवासिनः ग्रहणम् अवलोकितवन्तः। खगोलविज्ञाने अरुचिवन्तः अपि बहवः जनाः स्वीयेषु छायाङ्कनयन्त्रेषु ग्रहणस्य दृश्याङ्कनं कृतवन्तः। एतत् चन्द्रग्रहणम् एशिया महाद्वीपं समेत्य ऑस्ट्रेलिया देशे, न्यूजीलैण्ड देशे, यूरोपवर्तिभागेषु चापि दृष्टिङ्गतः। यदा पृथ्वीग्रहः सूर्यचन्द्रयोः मध्यगतः भवति तदा पृथ्वीग्रहस्य छाया चन्द्रोपग्रहे भवति। फलतः च चन्द्रग्रहणं भवति। एतादृशं च चन्द्रग्रहणं केवलं पूर्णिमायाः रात्रौ एव सम्भवति। एतस्यां तिथौ मन्त्रोच्चारं, जपं, स्तोत्रादिपाठं च बहवः कृतवन्तः। तदा नाम ग्रहणकाले तावत् भगवदर्चा निषिद्धा भवति। तस्मात् मन्दिरेषु, गृहेषु च
मन्दिरपटाः न उद्घाटिताः आसन्। प्रातः च विध्यनुसारं मार्जनादिकं कृत्वा भगवदर्चा समारब्धा अस्ति। प्रधानमन्त्रिणः नरेन्द्रमोदिनः 75तमे जन्मदिवसावसरे भारतीय जनता युवा मोर्चा इत्येतेन प्रकल्पेन नमो युवधावनक्रमस्य आयोजनं सङ्कल्पितमस्ति। एतस्य अन्तर्गतं सेप्टेम्बर् मासस्य 17 दिनाङ्के देशस्य 75 स्थानेषु युगपत् धावनपराणि आयोजनानि भविष्यन्ति। सङ्कल्पिते प्रत्येकस्मिन् स्थाने 10,000तः 15,000 युवानः सहभागितां कुर्युः। एवं हि युगपत् प्रायः 10 लाख युवानः मद्यमुक्तभारतम् इत्येतं विषयमाधृत्य धावनपुरस्सरं प्रधानमन्त्रिणः जन्मदिनम् आचरिष्यन्ति। एतदर्थम् आयोजिते विशेषकार्यक्रमे नमो युवा रन् इत्येतस्य अर्धयुतकस्य अपि लोकार्पणम् अभवत्। केन्द्रीयमन्त्री मनसुख माण्डविया इत्यसौ उक्तवान् यत् प्रधानमन्त्रिणः नेतृत्वे देशेन अभूतपूर्वविकासः कृतः इति। 17 सितंबर से 2 अक्टूबर यानी कि प्रधानमंत्री जी के जन्मदिन से गांधी जी के जन्मदिन तक 15 दिन को देश और भारतीय जनता पार्टी सेवा पखवाड़ा के रूप में मनाती है। 11 साल के मोदी जी के प्रधानमंत्री के कार्यकाल के रूप में मोदी जी ने बहुत कुछ देश को दिया। अपने विचारों से, अपने कार्यों से आज देश तरक्की कर रहा है, देश आगे बढ़ रहा है, नया भारत का निर्माण हो रहा है। तत्रैव सांसदः तेजस्वी सूर्या इत्यसौ विज्ञापितवान् यत् एतस्य धावनकार्यक्रमस्य मुख्यनायकः मिलिन्द सोमण इत्यसौ भवेत्। विगतेषु 10 वर्षेषु च मद्यं विरुध्य प्रशासनेन कृतानि कार्याणि अपि असौ विज्ञापितवान्। नशा का जो इकोसिस्टम है वो नार्को टेररिज्म को, नार्को नक्सलिज्म को, क्रॉस बॉर्डर टेररिज्म को ये फंड भी करता है। और पिछले 10 साल में अपनी सरकार ने हैज डन सम इनक्रेडिबल वर्क व्हेन इट कम्स टू डिस्ट्रक्शन ऑफ ड्रग्स एंड दिस वॉर ऑन ड्रग्स। 2014 और 2024 में 24 लाख केजी का नारकोटिक्स सीज हो चुका है, उसका डिस्ट्रक्शन हो चुका है। दिस इज हाउ इंडिया इज फाइटिंग द वॉर ऑन ड्रग्स। झारखंड राज्यं नक्सलमुक्तं कर्तुं सुरक्षाबलानि सततं सम्बद्धानि विशेषाभियानानि प्रचालयन्ति। तावत् राज्यस्य नक्सलप्रभावितेषु क्षेत्रेषु आरक्षकाणां झारखंड जगुआर कोबरा बटालियन CRPF इत्येतेषां बलानां सैनिकाः बृहत्तमे स्तरे अन्वेषणाभियानं प्रचालयन्ति इति अवधातव्यम्। एतेषामेव प्रयासानाम् अन्तर्गतं पश्चिमवर्तिनः सिंहभूमजनपदस्य चाईबासा क्षेत्रे सुरक्षाबलानां नक्सलवादिनां च मध्ये संघर्षः जातः। तत्र एतस्मिन् संघर्षे सुरक्षाबलानि महती सफलताम् अर्जितवन्तः। तावत् सुरक्षाबलेन नक्सलसङ्घटनस्य क्षेत्रीयप्रमुखः अमित हासदा इत्येषः मारितः, यस्य उपरि 10 लाख रूप्यकात्मकः पुरस्कारः प्रशासनेन घोषितः आसीत्। चाईबासा पुलिस को गुप्त सूचना प्राप्त हुई थी कि भाकपा माओवादी का एक दस्ता गोइलकेरा थाना क्षेत्र के रेला पराल के आसपास के जंगली क्षेत्र में भ्रमणशील है। उक्त सूचना के आधार पर चाईबासा पुलिस एवं कोबरा 209 बटालियन की एक संयुक्त टीम का गठन किया गया और अभियान के दौरान पुलिस को देखते ही नक्सलियों के द्वारा फायरिंग शुरू कर दी गई। जवाब में पुलिस के द्वारा भी फायरिंग की गई। बाद में सर्च के दौरान हमें ये पता चला कि उक्त मुठभेड़ में भाकपा माओवादी का जोनल कमांडर 10 लाख का इनामी आप्टन उर्फ अमित हासदा ये मारा गया है। साथ में हमें हथियार और कारतूस इत्यादि बरामद हुआ है। आप्टन एक बहुत ही महत्वपूर्ण नक्सल कमांडर था और इस पर 95 से अधिक कांड दर्ज हैं तथा लगभग 1 दर्जन पुलिसकर्मियों की हत्या में एवं कई सारे मासूम नागरिकों की हत्या में यह शामिल रहा था। हरियाणा राज्यस्य मुख्यमंत्री नायब सिंह सैनी इत्येषः जलप्लवेन प्रभावितेभ्यः राज्येभ्यः सर्वसम्भवसहायतां समाकारितवान्।
असौ उक्तवान् यत् बृहत्तमायां संख्यायाम् अस्माकं भ्रातरः भगिन्यः च प्रभाविताः अभवन्। अत्यधिकवृष्ट्याः कारणेन बहूनि गृहाणि क्षतिग्रस्तानि अभवन्। अनेके च ग्रामाः दुष्प्रभाविताः जाताः। प्रभावितानां जनानां साहाय्यार्थम् अस्माभिः बृहत्तमयोजना सज्जीकृता। एतस्मिन्नेव क्रमे पञ्जाबराज्यं जलप्लवेन अत्यन्तं दुष्प्रभावितं जातम्। अस्मिन् दुःखसमये वयं पञ्जाबदेशेन स्मः इति असौ उक्तवान्। पंजाब और हिमाचल के अंदर आज पंचकुला से 15 ट्रक पंजाब के लिए यहाँ से झंडी दे करके रवाना करेंगे और 10 ट्रक हिमाचल प्रदेश के लिए जाएंगे। हमने सरकार लेवल के ऊपर भी राहत पहुंचाने का काम किया है और पार्टी मजबूती से लोगों तक राहत सामग्री पहुंचाने का काम कर रही है। हर रोज हर हमारे डिस्ट्रिक्ट से पंजाब के डिस्ट्रिक्ट में जो इफेक्टेड जिला है लोगों तक हमारे हरियाणा के लोग राशन पहुंचाने का काम कर रहे हैं। बिहार राज्यस्य मुख्यमंत्री नीतीश कुमारः राज्ये महिलानां स्वावलम्बनार्थं मुख्यमंत्री महिला रोजगार योजना इति वृत्त्यवसरयोजनाम् आरभत। एतस्याः योजनायाः अन्तर्गतं महिलानां वृत्त्यवसरार्थं 10,000 रूप्यकाणाम् आर्थिकसाहाय्यं दीयते। एतदर्थं मुख्यमंत्री ह्यः नगरीयमहिलाभ्यः ऑनलाइन पोर्टल इति अध्यन्तर्जालम् अपि जागरूकताभियानं प्रारब्धवान्। कार्यक्रमस्य अनन्तरं मुख्यमंत्री सीवानं गतवान्, यत्र सः अनेकासां विकासपरियोजनानां शिलान्यासं कृतवान्। सीवान इत्यत्र मुख्यमंत्री प्रायः 58,500 कोटि रूप्यकाणां 9 प्रमुखाणां परियोजनानां शिलान्यासं कृतवान्। संयुक्त राज्य अमेरिका देशस्य राष्ट्रपतिः डोनाल्ड ट्रम्प इत्यसौ हमास समूहार्थम् अन्तिमं समाह्वानं प्रकाशितवान्। तावत् असौ तत्र उक्तवान् यत् बन्धकान् यदि न परित्यजन्ति तर्हि गभीरपरिणामान् ते सम्मुखीकरिष्यन्ति। हमास पक्षतः च उत्तरम् आगतं यत् वयं विचारयामः इति। भारतीयेन हॉकी दलेन 4-1 इत्यन्तरालेन हीरो एशिया चषकः जितः अस्ति। 26,200तमे विश्वचषके स्पर्धार्थम् अधुना एतत् दलम् अर्हं जातम्। प्रधानमन्त्री मोदी एतत् क्षणं गौरवत्वेन प्रतिपादितवान्। सिनर इत्येतं पराजित्य स्पेन देशीयः अल्कराज इत्यसौ US ओपन इति कीर्तिमानं जितवान्। विश्वस्मिन् विश्वे उत्कृष्टक्रीडकस्य अपि कीर्तिमानम् असौ जितवान् इति। एतत् हि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।